इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि तिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य दृश्यश्रव्यपरान्तर्जालीय माध्यमेन गुजरातस्य राजकोटनगरे अखिल भारतीय आयुर्विज्ञान संस्थानस्य आधारशिला स्थापिता। प्रधानमन्त्रिणा उक्तं यत् राष्ट्र पूर्णसन्नद्धतया सूच्यौषधिदानाय तत्परः अस्ति। देशे कोविड-19 महामार्याः सूच्यौषधे प्रदानाय अभ्यासः आगामि जनवरीमासस्य 2 दिनांकतः भविष्यति। कोविड-19 महामार्यया साम्प्रतं देशे स्वस्थीभूतानां मितिः 96.04 इति संजाता। ख्रीष्टीय नववर्ष समारोहेषु जनसम्मर्दवारणाय अद्य रात्रौ 11 वादनतः श्वः प्रातः 6 वादनं यावत् गत्यावरोधः सुनिश्चितः। तथैव श्वः अपि भविष्यति। अपि च अग्रिमा कृषिसंघैः सह सम्भाविता वार्ता आगामि मासस्य 4 दिनांके भविष्यति। कोरोना महामारीं विरुध्य देशम् ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य सङ्कल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिकदौर्यं परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य दृश्यश्रव्यपरान्तर्जालीय माध्यमेन गुजरातस्य राजकोटनगरे अखिल भारतीय आयुर्विज्ञान संस्थानस्य आधारशिला स्थापिता। अवसरेऽस्मिन् प्रधानमन्त्रिणा निगदितं यत् निवर्तमानोऽयं ख्रीष्टाब्दः स्वास्थ्यसंकटैः परिपूर्णमासीत्। 21अधिक-2000 वर्षं समाधानस्य भविष्यति। तेनोक्तम् अनेन सर्वकारेण स्वास्थ्यक्षेत्रे समग्रदृष्ट्या सह कार्यं कृतम्। निवारक उपायैः सह अत्याधुनिक सुविधासु अपि कार्यारब्धा अस्ति। तेन अग्रे उक्तं यत् राष्ट्र पूर्णसन्नद्धतया सूच्यौषधिदानाय तत्परः अस्ति। श्रीमोदिना भणितं यत् आयुष्मान् भारत योजनया निर्धनानां 30,000 कोटि रूप्यकाणि सुरक्षितानि। अनया योजनया न्यूनधनत्वात् निदानस्य असुगमतायाः समस्यया मोचिता। निर्गत दशकद्वयोः सुदृढ चिकित्सीय संरचनायाः वरिवर्धनाय मोदिना गुजरातप्रदेशं प्रशंसितम्। अग्रे चोक्तं तेन यत् आयुर्विज्ञान संस्थानमिदं स्वास्थ्य सम्पर्कीय श्रृंखलां दृढीकरिष्यति। विशिष्टावसरेऽस्मिन् प्रदेशस्य मुख्यमन्त्रिणा विजय रूपाणी वर्येण प्रोक्तं यत् राज्यस्य सुदूरस्थेषु क्षेत्रेषु अपि स्वास्थ्य सौविध्यं प्रापणाय संस्थेयं महतीं भूमिकां निर्वक्ष्यति। गुजरात प्रदेशस्य राज्यपालेन आचार्य देवव्रतेन साकं स्वास्थ्यमन्त्री डॉ हर्षवर्धनः, केन्द्रीय स्वास्थ्य राज्यमन्त्री अश्विनीकुमार चौबे वर्यश्च अवसरेऽस्मिन् उपस्थिताः आसन्। देशे कोविड-19 महामार्याः सूच्यौषधे प्रदानाय अभ्यासः आगामि जनवरीमासस्य 2 दिनांकतः भविष्यति। केन्द्रीय सर्वकारेण राज्यानि केन्द्रप्रशासित प्रदेशाश्च सूच्यौषधिदानाय सुनिश्चितां व्यवस्थां कर्तुं समादिष्टाः। केन्द्रीय स्वास्थ्य सचिवः राजेश भूषणः उक्तवान् यत् सूच्यौषधे अभ्यासाय राज्यानां प्रमुख सचिवैः अन्यैः जनैश्च साकं एकं उच्चस्तरीयोपवेशनं विहितम्। राज्यानां राजधानीषु न्यूनतम 3 स्थलेषु अस्याः सूच्यौषधिदानस्य अभ्यासो भविष्यति इति। महाराष्ट्र केरलयोः राजधानीभ्यां सह अन्येषु निर्दिष्टेषु नगरेषु अपि सूच्यौषधिदानाभ्यासः भविष्यति। देशे विगते 24 होरावधौ कोविड-19 संक्रमणस्य 21,821 सहस्रसंख्यकाः नवीनानि प्रकरणानि प्रकाशे आयान्ति। अद्यावधौ देशे संक्रमितानां समग्रसंख्या 74,668 सहस्राधिकैककोटि जाता। स्वास्थ्यमन्त्रालयेन निगदितं यत् विगते अहोरात्रे 99,200 संख्यकाः जनाः कालकवलिताः अभवन्। सम्प्रति देशे सक्रिय संक्रमितानां संख्या 55,657 सहस्रं जायते। अपि च
नवत्रिंशदधिकैकशतोत्तर षड्विंशतिसहस्रं जना स्वस्थीभूय गृहं प्रत्यागता। एवञ्च साम्प्रतं देशे स्वस्थीभूतानां मिति 96.04 परिमिता संजाता। भवन्तः भवत्यश्च संस्कृतवार्ताया संस्करणमिदं इदानीम् आकाशवाणीतः शृण्वन्ति। सममेव कार्यक्रमोऽयं आकाशवाण्या वेबफलके www.newsonair.com इत्यत्र न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र चापि उपलब्धो भविष्यति। अग्रिमा कृषिसंघैः सह सम्भाविता वार्ता आगामी मासस्य 4 दिनांके भविष्यति। ह्यस्तनीया षड्तमा वार्ता सकारात्मक परिस्थितौ आशास्पदं च अभवदिति कृषिमन्त्रिणा नरेन्द्रसिंह तोमरेण उक्तम्। मन्त्रिणा च आन्दोलनरतान् संघान् आह्वयन् निगदितं यत् शीतस्य दुष्प्रभावं दृष्ट्वा वृद्धाः, बालाः, महिलाश्च आन्दोलनस्थलात् प्रत्यावर्तितव्याः इति। शिक्षामन्त्री रमेश पोखरियाल निशंकः अद्य सायंकाले 6:00 दशमी द्वादशी कक्षयोः सीबीएसई बोर्ड परीक्षायाः तिथेः घोषणां करिष्यति। एतस्मात् प्राक् शिक्षकैः सार्धम् आभासीय माध्यमेन संजातायां वार्तायां तेन प्रतिपादितं यत् केन्द्रीय माध्यमिक शिक्षा बोर्ड 20-21 सत्रस्य परीक्षायै आवश्यकीं सन्नद्धतां साधयिष्यति। असौ प्रोक्तवान् यत् छात्राणां, शिक्षकाणां, अभिभावकानां च प्रस्तावानुसारं परीक्षाया व्यवस्था सम्यक्तया क्रियमाणा अस्ति। सर्वकारेण ख्रीष्टीय नववर्ष समारोहेष् जनसम्मर्दवारणाय अद्य रात्रौ 11:00 श्वः रात्रिं यावत् गत्यावरोधः सुनिश्चितः। श्वः प्रातः 6:00 रात्रौ 11:00 यावत् व्यवस्था पूर्ववर्ती स्थास्यति। अवरोधावसरे जनानां वस्तुवाहनानां वा आवागमनं निर्बाधं भविष्यति। ब्रिटेनदेशे संजातस्य नवप्रकारस्य संक्रमणस्य राजधान्यां प्रसावरोधितुं निर्णयोऽयं गृहीतः। देहल्याः मुख्यसचिवेन नागर आपदा प्रबन्धन प्राधिकरणस्य अध्यक्षेण विजयदेवेन स्व आदेशे निर्दिष्टं यत् देहल्याः सर्वेऽपि मण्डलाधीशाः, आरक्षि उपायुक्ताः, सम्बन्धिनश्च अन्येऽपि अधिकारिण अस्य आदेशस्य सुदृढरीत्या परिपालनं कुर्युः। देशे राष्ट्रिय राजमार्गस्थेभ्यः यातायात कर संग्रह केन्द्रेभ्यः गमनागमनात् प्राक् स्वचतुश्चक्रीय वाहनेष् फास्टैग इत्याख्यस्य पारगामी चिटिकायाः संश्लेषणं स्वारभ्य अनिवार्यम् अस्ति। राजमार्गमन्त्रालयेन निर्दिष्टं येन हि जनानां समयहानिः, ईंधनहानिश्च वारयितुं शक्यते। मन्त्रालयेन अधिसूचनया 17-द्विसहस्रतमात् प्राक् कृतेष् वाहनेष् अपि चिटिकैषा अनिवार्या कृता। पंजाब सर्वकारः स्व आरक्षकबलेष् आतंकवादरोधी क्षमतां सबलीकर्तुं ड्रोन माध्यमेन अस्त्राणि, मादक पदार्थानि च रोद्धुं एसपीवी इति विशेष उद्देश्यात्मकस्य व्यवस्थायाः निर्णयं कृतम्। अस्य प्रदेशस्य आरक्षिणः प्रवक्त्रा प्रोक्तं यत् गतबुधवासरे पंजाब मन्त्रिमण्डलेन परिवर्तनैः, पुनर्गठनैः साकं इदं विधेयकं पारितम्। निवर्तमानस्य वर्षस्य अन्तमभिलक्ष्य आकाशवाण्याः 20-20 वार्ता इति नामात्मकं कार्यक्रमः 9:30 प्रसारणाय अनुमोदितः। कार्यक्रमस्य अस्य प्रसारणं आकाशवाण्याः FM गोल्डाख्येन प्रसारमाध्यमेन विधास्यते। अयं उत्सवः कार्यक्रमः वर्षारम्भस्य च हर्षाभिवर्धनाय च अस्ति। मुख्यवार्ताः पुनरेकवारम्। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य दृश्यश्रव्यपरान्तर्जालीय माध्यमेन गुजरातस्य राजकोट नगरे अखिल भारतीय आयुर्विज्ञान संस्थानस्य आधारशिला स्थापिता। प्रधानमन्त्रिणा उक्तं यत् राष्ट्रः पूर्णसन्नद्धतया सूच्यौषधिदानाय तत्परः अस्ति। देशे कोविड-19 महामार्या सूच्यौषधे प्रदानाय अभ्यासः आगामि जनवरी मासस्य 2 दिनांकतः भविष्यति इति वार्ताः।